श्रीहरये नमः। श्रीमद्भागवतपुराणं दशमस्कन्धः पूर्वार्धः। अथ प्रथमोऽध्यायः। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययोः राज्ञां चोभयवंश्यानां चरितं परमाद्भुतं यदोश्च धर्मशीलस्य नितरां मुनिसत्तमः तत्रांशेनावतीर्णस्य विष्णोर्वीर्याणि शंशनः अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात् निवृत्ततर्षैरुपगीयमानात् भवौषधाश्रोत्रमनोभिरामात् कवुत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात् पितामहा मे समरे मरञ्जयैः देवव्रताद्यातिरतैस्तिमिङ्गिलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन् वत्सपदं स्म यत्प्लवाः द्रौण्यस्त्र विप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गत आत्तचक्रः मातुश्च मे यः शरणं गतायाः वीर्याणि तस्या किल देहभाजाम् अन्तर्बहिः पुरुषकालरूपैः प्रयच्छदो मृत्युमुतामृतं च माया मनुष्यस्य वदस्व विद्वन् रोहिण्यास्तनयः प्रोक्तो रामः सङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना कस्मान्मुकुन्दो भगवान् पितुर्गेहात् व्रजं गतः क्व वा संज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः व्रजे वसन् किमकरोत् मधुपुर्यां च केशवः भ्रातरं चावदीत् कंसं मातुरद्धाददर्हणम् देहं मानुषमाश्रित्य कतिवर्षाणि वृष्णिभिः यदुपुर्यां सखावात्सीत् पत्न्यः कत्यभवन् प्रभोः एतदन्यच्च सर्वं मे मुने कृष्णविचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्धदानाय विस्तृतं नैषादिदुस्सहाक्षुण्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्भोजच्युतं हरिकथामृतं सूत उवाच एवं निशम्य भृगुनन्दनसाधुवादं वैयासकिः स भगवानत विष्णुरातं प्रत्यर्च्य कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवतप्रधानः श्रीशुक उवाच सम्यग्व्यवसिता बुद्धिः तव राजर्षि सत्तम वासुदेवकथायां ते यज्जाता नैष्ठिकीरतिः वासुदेवकथाः प्रश्नः पुरुषां स्त्रीन् पुनातिः वक्तारं पृच्छकं श्रोतॄन् तत्पादसलिलं यथा भूमिर्दृप्तनृपव्याज दैत्यानीकशतायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययो गौर्भूद्वाश्रुमुखी खिन्ना क्रन्दन्ती करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वम् अवोचत ब्रह्मा तदुपधार्यात सह देवैस्तया सह जगाम सत्रिनयनस्थिरं क्षीरपयोनिधेः तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषसूक्तेन उपतस्ते समाहितः गिरं समादौ गगने समीरितां निशम्य वेदास्त्रिदशानुवाचः गां पौरुषीं मे शृणुतामराः पुनः विधीयतामाशु तथैव माचिरं पुरैव पुंसावधृतो धराज्वरो भवद्भिरंशैर्यदुषूपजन्यतां स यावदुर्व्यापरमीश्वरेश्वरः स्वकालशक्त्या क्षपयंश्चरेद्भुवि वसुदेव गृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरस्त्रियः वासुदेवकलानन्तः सहस्रवदनस्वराट् अग्रतो भविता देवो हरेः प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुनांशेन कार्यार्थे सम्भविष्यति
श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वास्य च महीं गीर्भिः स्वधाम परमं यया शूरसेनो यदुपतिः मथुरामावसन्पुरीं मधुराञ्चूरसेनांश्च विषयान् बुभुजे पुरा राजधानी ततः साभूत् सर्वयादवभूभुजा मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु गर्हिचिच्चौरिः वसुदेव कृतोद्वहः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत् उग्रसेनः सुतः कंसः स्वसुःप्रियचिकीर्षया रश्मीन् हयानां जग्राह रौक्मै रथशतैर्वृतः 400 पारिबर्हं गजानां हेममालिनाम् अश्वानामयुतं सार्धं रथानां च 300 दासीनां सुकुमारीणां द्वेषते समलङ्कृते दुहित्रे देवकः प्रोदोत् याने दुहितृवत्सलः शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयः समं प्रयाणप्रक्रमे तावत् वरवध्वो सुमङ्गलो पतिप्रग्रहिणं कंसम् आभाष्याः अशरीरवाक् अस्यास्त्वामष्टमो गर्भः हन्तायां वहसे बुध इत्युक्तः सक्कलः पापो भोजानां कुलपांसनः भगिनीं हन्तुमारब्धः खड्गपाणिकचे गृहीत तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिसान्त्वयन् वसुदेव उवाच श्लाघनीयगुणशूरैः भवान् भोजयशस्करः स कथं भगिनीं हन्यात् स्त्रियम् उद्वाहपर्वणि मृत्युर्जन्मवतां वीर देहेन सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देही कर्माणि गोवशः देहान्तरमनुप्राप्य प्राक्तनं त्यजते वपुः व्रजं स्तिष्ठन् पदैकेन यथैवैकेन गच्छति यथा तृणजलूकैवं देही कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनापि निविष्टचेतनः दुष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत् किमपि ह्यपस्मृतिः यतो यतो धावति दैवचोदितो मनोविकारात्मकमापपञ्चसु गुणेषु मायारचितेषु देह्यसौ प्रपद्यमानः सहतेन जायते ज्योतिर्यतैवोदकपार्थिवेश्वदः समीरवेगानुगतं विभाव्यते एवं स्वमायारचितेष्वसौ पुमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचिद्रोहम् आचरेत् स तथाविधः आत्मनः क्षेममन्विच्छन् द्रोग्धुर्वै परतो भयो एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीम् इमां त्वं दीनवत्सलः श्रीशुक उवाच एवं स सामभिर्भेदैः बोध्यमानोऽपि दारुणः न न्यवर्तत कौरव्य पुरुषादान् अनुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानगदुन्दुभिः प्राप्तं कालं प्रतिव्योढुम् इदं तत्रान्वपद्यत मृत्युर्बुद्धिमता बोह्यो यावद्बुद्धिबलोदयं यद्यसौ न निवर्तेत नापराधोऽस्ति देहिनः प्रदायं मृत्यवे पुत्रान् मोचये कृपणामिमां सुता मे यदि जायेरन् मृत्युर्वा न म्रियेत चेत् विपर्ययो वा किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृत्तः पुनरापतेत् अग्नेर्यथा दारुवियोगयोगयोः अदृष्टतोऽन्यन्न निमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोग वियोगहेतुः
एवं विमृश्य तं पापं यावदात्मनिदर्शनं पूजयामास वै शौरिः बहुमानः पुरःसरो प्रसन्नवदनां भोजो नृशंसं निरपत्रपं मनसा दूयमानेन विकसन्निदमब्रवीत् वसुदेव उवाच न ह्यस्यास्ते भयं सौम्य यद्वागाः शरीरिणी पुत्रान् समर्पयिष्येस्या यतस्ते भयमुत्थितो श्रीशुक उवाच स्वसर्वदान्निवव्रते कंसस्तद्वाक्यसारवित् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहो अथ काल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रसुषुवे चाष्टौ कन्यां चैवानुवत्सरं कीर्तिमन्तं प्रथमजं कंसायोनकदुन्दुभिः अर्पयामास कृच्छ्रेण सोऽनृतोदधिविह्वलः किं दुस्सहं नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदर्यानां दुस्त्यजं किं धृतात्मनां दृष्ट्वा समत्वं तच्चौरेः सत्ये चैव व्यवस्थितिं कंसस्तुष्टमना राजन् प्रहसन्निदमब्रवीत् प्रतीयातु कुमारोऽयं न ह्यस्मादस्ति मे भयम् अष्टमात् युवयोर्गर्भात् मृत्युर्मे विहितः किल ततेति सुतमाधाय ययावानकदुन्दुभिः नाभ्यनन्दत तद्वाक्यम् असतो विजितात्मनः नन्दाध्याये व्रजे गोपाः याश्चामीशां च योषितः वृष्णयो वसुदेवाद्याः देवक्याद्या यदुस्त्रियः सर्वे वै देवता प्रायाः उभयोरपि भारत ज्ञातयो बन्धुसुहृदः ये च कंसमनुव्रताः एतत् कंसाय भगवान् शशंसाभ्येत्य नारदः भूमेर्भारायमाणानां दैत्यानां च वधोद्यमो ऋषेर्विनिर्गमे कंसो यदोन्मत्वा सुरानिति देवक्या गर्भसम्भूतं विष्णुं च स्ववदं प्रति देवकीं वसुदेवं च निगृह्य निगडैर्गृहे जातमहन् पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा गृह्णन्ति ह्यसुतृपो लुब्धाः राजानः प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग् विष्णुना हतं महासुरं कालनेमिं यदुभिः स व्यरुध्यत उग्रसेनं च पितरौ यदुभोजान्दकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रथमोऽध्यायः। हरिः ॐ तत्सत्। श्रीकृष्णार्पणमस्तु।